गुरुभ्यो नमः मम नाम वैष्णवेष्टी इदानीं वेलमानूर सर्वकार्य उच्च विद्यालये सप्तमी कक्षायां पठामि। मम पिता कलामण्डलम् शिवदासः भवति। सः कदागेल्यां चेण्डा नामकं वाद्यं वादयति। मम माता आचिन्यल् देवी दुर्गा भवति। सा दमयन्ती सती पांचाली कृष्णः धर्मपुत्रः इत्यादीनि कथापात्राणि वेदिकायाम् अवतारयन्ती अस्ति। अहमपि कदागेलीं वेदिकायाम् अवतारयन् अस्मि। इदानीं हस्तलक्षणदीपिकायां निर्दिष्टा आधारमुद्रा अवतारयामि। हस्तपताको मुद्राख्या कडवो मुष्टिरित्यपि कर्तरी मुखसञ्जच्छ शुकतुण्डकपित्तक हंसपक्षच्च शिखरो हंसास्य पुनरञ्जलि अर्थचन्द्रच्च मुगुरो भ्रमरसूचिका मुग पल्लवत्रिपदागश्च मृगशीर्षाः यस्तत पुनः सर्पशिरसं चे वर्तमानक इत्यपि अरालऊर्णनापश्च मुकुलकडगा मुग चतुर्विंशतिरित्येते करा शास्त्रज्ञा सम्मत। पताक मुद्राख्यम् कडकम् मुष्टि कर्तरी मुखम् शुकतुण्डम् कपित्तकम् हंसपक्षम् शिखरम् हंसास्यम् अन्यगि अर्थचन्द्रन् मुकुरम् भ्रमरम् सूचिकामुखम् पल्लवम् त्रिपताक मृगशीर्षम् सर्पशिरस् वर्तमानकम् अरालम् ऊर्णनाभम् मुकुलम् कडगामुखम्। अहम् इदानीं दक्षयागे इन्द्रस्य वेषम् अवतारयामि। अरविन्द भवतनय अरविन्द भवतनय सुभगे किंगिल